बोलो दुर्गा मैया की। ओम जितनेन जितनमय जन्त देवास्तानि धर्माणि प्रथमान्यासन्नाते हनाकं महिमानः सचन्द्र पूर्वे सात्याः शान्तिदेवाः। हरिः ओम् एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ती प्रचोदयात्। हरिः ओम् तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्र प्रचोदयात्। हरिः ओम् रामदूताय विद्महे वायुपुत्राय धीमहि तन्नो हनुमत् प्रचोदयात्। हरिः ओम् नन्दनन्दनाय विद्महे यशोदानन्दनाय धीमहि तन्नो कृष्ण प्रचोदयात्। हरिः ओम् कात्यायन्यै च विद्महे कन्याकुमार्यै च धीमहि तन्नो दुर्गा प्रचोदयात्। श्रीवन्दिकाव्यकुलजम्बकपाटलाब्जै पुण्या गजानि करवीलरसाल पुष्पै बिल्वप्रवाह तुलसी दलमञ्जरे वे त्वं पूजयामि जगदीश्वरने प्रसीद। नाना सुगन्ध पुष्पाणि यथा कालोद्भवानि च पुष्पाञ्जलिर्मया दत्ता गृहाणि परमेश्वरी। मंत्र पुष्पांजलिं समर्पयामि श्री भगवती दुर्गा दिव्यै नमः। बोलो दुर्गा मैया की।